ॐ अस्य आदित्यहृदयस्तोत्रस्यागस्त्य ऋषिः अनुष्टुप् छन्दः आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मविद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीत् राममगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरिन्वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपं नित्यम् अक्षयं परं शिवं सर्वमङ्गल्यमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं मायुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्त्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्थितिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाः प्राणऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णो सदृशो भानुर्हिरण्यरेतादिवाकरः हरिद्वश्वः सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोशुमान् हिरण्यगर्भः शिरीषः तपोनहस्कारो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्त्यमो वेदी रम्यजुः धनरुष्टिरपां मित्रो विन्ध्यविधिप्लवङ्गमः आपतिमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभावोद्भवः नक्षत्रग्रहताराणां दीपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितान्मते कृतघ्नघ्नाय देवाय ज्योतिषापतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिविघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तमेष सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गवस्थितिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां दैवाच्च कृतवैच्चव ऋतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परं प्रभुः येन मापत्सुगुच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कच्छिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो गस्त्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्षितपत्वेदं परं हर्षं वाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थ समुवागमत् सर्वयत्नेन महता हृतस्तस्य वेदभवत् अथर्ववीरवदन निरीक्ष्य रामं मुदितनाः परमं प्रहक्ष्यमाणः निशिचरपति सक्षयं विदित्वा सुरगणमध्यगतो वचेस्त्वरेति इति वाल्मीकि रामायणे अगस्त्य प्रोक्तमादित्य हृदय स्तोत्रं सम्पूर्णम्।